ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोतगिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयुषुः शिवतमा शिवम् बभूवते धनुः शिवासरव्यायातवतया नो रुद्रमृडय याते रुद्रशिवातनोरघोरापापकासिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसेः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि गुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असद अध्यवोचदधिभक्ता प्रथमो दैव्याभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभुत बभ्रुस्सु मङ्गलः ते चेमागुम् रुद्रा अभितो दिक्षु सिता सहस्रसो वैशागुम्भेण ईमहे असव्यावसर्पति नीलग्रे भाविलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सधृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्रियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते शुधे निशीर्य शिल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भूत अनेशन्नः शेषव आभुरस्य निषङ्गदिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दुष्टवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् नृणक्तु विश्वतः अथो य इषुदिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय विशिमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्दानाम् पतये नमो नमो हरिकेशायोपवीतिरे पुष्टानाम् पतये नमो नमो भवस्य हेच्यै जगताम् पतये नमो नमो रुद्राय तथा विनेक्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कुताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतेनाम् पतये नमो नमः पुत्रभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्थेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायोनाम् पतये नमो नमो निचेरवे परिचयारण्यानाम् पतये नमो नमः सृकाभिभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्जरभ्रप्रगृन्तानाम् पतये नमो नमः उष्णेक्षिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो दन्द्वाभिभ्यश्च वो नमो नम आतन्पानेभ्यः प्रतिददानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वमद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो
दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविद्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्तृगुम्भरीभ्यश्च वो नमो वृक्षेभ्यो कृत्सपदिभ्यश्च वो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुगुर्भ्यो दन्वगुर्भ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वभ्यस्त्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शपिभिष्ठाय च नमो मेधुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आसवेशाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्रियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः गुर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो मन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुचेनाय च आशुरथाय च नमः सोराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्टवे च प्रमुर्षाय च नमो दूताहि च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तेष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च मथ्याय नमः काट्याय च नीप्याय च नमः सोज्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः गीत्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर ओं हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वथाय च दूरे वथाय च नमो हन्त्रे च हनीयसे च नमो वृद्धेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्च्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः शिष्याय च पेन्याय च नमः शिखत्याय च प्रभाख्याय च नमः इरिण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो ह्रय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्म्याय च सूर्याय च नमः पर्ण्याय च पर्णसज्याय च नमोपगुरमाणाय चाभिघ्नते च
नम आख्यदे च प्रख्यदे च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो भिक्षेणकेभ्यो नमो विचन्वत्केभ्यो नम आनुहतेभ्यो नम आमीभत्केभ्यः द्रावे अन्धसस्पदे दरिद्रन्नीललोहिता येषाम् पुरुषाणाम् येषाम् वसूनामाभिर्मा रोमो येषाम् किञ्चनामवतो या ते रुद्र शिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजेवसे इमागुम् रुद्राय तमसे कपर्दिने क्षेद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन् अनातुरम् मृडानो रुद्रोतनो मयस्कुधिक्षेद्वीराय नमसा विधेमते यश्चञ्जयोश्च मनुराय जेपित तदस्यामतवरुद्रप्रणीतौ मानो महातमतमानो अर्धकम् मानवुक्षन्तमतमानवुक्षितम् मानो पथे पितरम् भोत मातरम् प्रियामानस्तनवो रुद्ररीरिषः मानस्तोके तनये मान आयुषुमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितोऽवधिर्नविष्मन्तो नमसा विधेमते आराते गोग्नभुतपूरुषज्ञे क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अथिजदेव ब्रूह्यवाचनः शर्म यच्छद्र्वाः स्तुहि श्रुतम् गर्त सदम् विमानम् मृगन्न भेवम् उपहर्तृमुग्नम् मुडाचरिद्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निपवन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिर्खायोः नमस्तिरामगवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृया मेढुस्तमशिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचर पिनाकम् बिभ्रदागहि विक्रीत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्भेतयोऽन्यस्मन्निपवन्तु ताः सहस्राणि सहस्रदा बाह्वोस्तव एतयः तासामीचानो भगवः पराचेरामुखाकृधे सहस्राणि सहस्रसो ये रुद्राधिभूम्याम् तेषागुम् सहस्रयोजने बधन्वानि तन्मसि अस्मिन् महच्चर्णवेऽन्तरिक्षे भवा अथि नीलग्रीवास्य दिगन्ठाः सर्वा धक्षमाचराः नीलग्रीवास्य दिगन्ठा दिवगुम् रुद्रावपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविजन्ति मात्रेषु विपतो जनानो ये पथाम्बतिरक्षय ऐलपुरायव्युधः ये तीर्थानि प्रचरन्ति सुकावन्तो निषङ्गिणः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुम् सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् ये अन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिष्टस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचे दशोदे चेतसोर्त्वास्तेभ्यो नमस्ते नो मुडयन्तु तेयम् विष्णो यश्च नो द्वेषितम् भोजम् भेददामि त्रयम्बकम् विजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारकमन्धनार्मुक्षोर्मुक्षे यमामृतातो यो रुद्रो अग्नो यो अप्स्वयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि स्विषु सुधन्वायो विश्वस्य खयति भेषजस्य यक्षामहे सौमनसाय रुद्रम् नमोभिर्देवमसुरम् दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शरः एते सहस्रमैकम् पाशामूर्चो मर्चाय हन्तवे तान् यज्ञस्य माया सर्वानवययामहे मूर्च्छवे स्वाहा मूर्च्छवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रोमा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि मम सर्वापमृत्युर्नस्य द्वायुर्वर्धताम् ॐ शान्तिः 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 हरिः ओम् अज्ञा विष्णो स्वजोषसेवा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम्
वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे श्रुश्च मे चित्तञ्च